नमस्कार मित्राणि शुभसन्ध्या। संस्कृत व्याकरण सम्पर्के ये केपि पठितुम् इच्छन्ति पुनश्च शिक्षाशास्त्री प्रवेशपरीक्षार्थं ये केपि सिद्धतां कुर्वन्ति तेषां सर्वेषां कृते एव सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति। सत्रे वयं सम्प्रति चर्चयामः एव संस्कृतव्याकरणस्य स्त्रीप्रत्ययसम्पर्के। कश्चन अत्यन्त महत्वपूर्ण भागः भवति। प्रत्येकेषु प्रतियोगितासु परीक्षासु एव एतस्मात् सन्दर्भात् प्रश्नाः समागच्छन्ति एव। शिक्षाशास्त्र प्रवेश परीक्षायामपि न्यूनाद्न्यूनम् अङ्कद्वयमेव स्त्रीप्रत्ययः आगच्छति एव। अतः अत्यन्तं महत्वपूर्णं भागं भवति एव। एतस्मिन् सन्दर्भे वयमपि स्वतन्त्रं प्राक्टीस् सेट् अपि निर्मितवन्तः। तस्य लिङ्क् अपि डिस्क्रिप्शन् मध्ये अस्ति। पुनश्च समूहेषु अपि भवन्तः प्राप्तुम् अर्हन्ति। तत्रापि गत्वा भवन्तः भागग्रहणं कुर्वन्तु। अनन्तरम् अत्र आगत्य प्रश्नपत्रस्य अपि मूल्याङ्कनं कुर्वन्तु एव। सम्प्रति प्रारम्भं कुर्मः एव। पूर्वमपि वयं शब्दरूपाणां सम्पर्के, धातुरूपाणां सम्पर्के, सन्धिसम्पर्के, पुनश्च उपसर्गाणां सम्पर्के अपि भिन्नभिन्न सन्दर्भे चर्चां कृतवन्तः एव। यदि तान् वीडियोन् भवन्तः न दृष्टवन्तः, उपरि ऐ बटन् मध्ये अस्ति एव, गत्वा द्रष्टुम् अर्हन्ति। सम्प्रति पश्यन्तु, प्रत्यय इत्युक्ते किम्, अनन्तरं पश्यन्तु स्त्रीप्रत्यय इत्युक्ते किम्, अनन्तरमेव प्रश्नोत्तरेषु भागं ग्रहणं कुर्मः एव। प्रारंभिक समय प्रश्न अस्ति एव। प्रारंभिक समय उल्लिखित अस्ति प्रत्ययः नाम किं जानीमः। स्त्री इति शब्दं कदाचित् भवन्तः श्रुत्वा अर्थम् अवगच्छन्ति, किन्तु प्रत्यय इत्युक्ते किं, तस्य का परिभाषा अस्ति। प्रत्यय इत्युक्ते भवति प्रतीयते ज्ञायते इति प्रत्ययः, प्रतीयते ज्ञायते विधीयते इति प्रत्ययः। अत्र प्रत्ययः विषये पाणिनि व्याकरणे तृतीय अध्याये उल्लिखितः अस्ति, भवन्तः द्रष्टुम् अर्हन्ति एव। तथा परश्च इति एव तथा तृतीय अध्याये एव द्वितीय सूत्रे एव उल्लिखितः अस्ति एव। प्रतीयते ज्ञायते विधीयते इति प्रत्ययः। प्रत्यय किं भवति, यद्दृष्ट्वा पदस्य पूर्णं ज्ञानं वयं प्राप्नुमः तदेव प्रत्ययः इति उच्यते। यथा एकम् उदाहरणं स्थापयामि। एकम् उदाहरणम् अस्ति एव, पठति इति। इदानीं पठति मध्ये प्रत्ययः कः भवति, नाम ति प्रत्ययः अत्र अस्ति। पठति मध्ये प्रत्ययः भवति ति प्रत्ययः। अत्र पठ किमस्ति, मूलरूप धातु भवति पठ, अनन्तरं ति अस्ति पठति। इदानीं पठ धातुः शाकं यदा किं भवति, ति प्रत्ययस्य योजनं भवति, योगः भवति, तदा पठति इति सम्पूर्णपदस्य ज्ञानं भवति। तत्र वयं ज्ञातुं पारयामः लट् लकारस्य प्रथम पुरुष एकवचने तत् पदम् अस्ति इति। एतत् सर्वमपि अस्माकं ज्ञानं भवति एव। अतः वक्तुं शक्नुमः एव, येषां दर्शनेन, येषां ज्ञानेन यद्दृष्ट्वा वयं शब्दस्य अथवा पदस्य सम्पूर्णं ज्ञानं प्राप्नुमः तदेव प्रत्ययः इति। यथा अत्र बालकः इति प्रत्यय, बालकः इति पदमस्ति। इदानीं बालकः मध्ये विसर्गः अस्ति, विसर्गः एकं किं भवति, प्रत्ययः भवति। यथा किमस्ति, बालकः प्रातिपादिकम् अस्ति, किन्तु विसर्गं दृष्ट्वा वयं ज्ञातुं पारयामः, ओहो अत्र सुप्रत्ययस्य एव प्रयोगः भवति इति। अतः प्रत्ययस्य कार्यं किं भवति, नाम प्रत्ययं दृष्ट्वा प्रत्ययः नूतनशब्दस्य निर्माणं करोति। धातु अथवा प्रातिपादिकेन सह प्रत्ययं मिलित्वा कस्यचित् नूतनपदस्य अथवा पदस्य एव सृष्टिः करोति एव। यदि पश्यामः चेत् प्रत्ययः पञ्चविधा भवन्ति। प्रश्नः कदाचित् भवितुमर्हति, प्रत्ययः कतिविधः, पञ्चविधा भवन्ति। इतोपि एकं विषयम् अत्र अस्माकं ध्यानं दातव्यं। परश्च इति अत्र लेखनस्य अभिप्रायः भवति, प्रत्ययः सर्वदा पदस्य अन्ते एव धातु अथवा प्रातिपादिकानाम् अनन्तरमेव प्रयोगः भवति। यथा बालकः मध्ये विसर्ग अन्ते अस्ति, पुनश्च पठति मध्ये ति इति रूपम् अत्र किम् अस्ति, अन्ते आगच्छति। अतः सर्वदा परश्च इत्युक्ते धातु अथवा प्रातिपादिकानाम् अनन्तरमेव एतेषां प्रयोगः भवेत् एव। पञ्चविधः प्रत्ययाः सन्ति। प्रारंभिक समय अस्ति सुप्रत्ययः। सुप्रत्यय इत्युक्ते किं, सु औजस् प्रातिपादिकानाम् अनन्तरं येषां प्रयोगः भवति ते भवन्ति सुप्रत्ययाः। सुप्रत्ययाः सु औजस्, यदा बालकः, बालकेन सह सु इति प्रत्ययस्य योगं भूत्वा एव बालकः इति शब्दस्य सृष्टिः भवति। अतः प्रारम्भिकसमये आगच्छति सुप्रत्ययः इति। अनन्तरं तिङ् प्रत्ययः कुत्र व्यवह्रियते एव, धातूनाम् अनन्तरमेव। धातवः सन्ति, तेषाम् अनन्तरमेव अधिकाधिकः प्रत्ययानाम्, एतेषां प्रत्ययानां प्रयोगो भवति एव। यथा पाठ इति धातुः अस्ति, अनन्तरमेव तत्र किं भवति, ति इति प्रत्ययस्य योगेन एव, तिङ् प्रत्ययस्य योगेन एव पठति इति रूपं भवति एव। तथैव अनन्तरमस्ति कृत् प्रत्ययः।
कृत् प्रत्ययः धातु अथवा शब्दानाम् अनन्तरमे भवति अनन्तरं ये खलु विशेष विशेषणरूपेण अथवा असमापिकक्रियरूपेण वाक्येषु व्यवहारं भवन्ति यथा शत्रु प्रत्यय भवतु तब प्रत्यय भवतु तबतु प्रत्यय भवतु नैकेषु स्थानेषु एतेषां विषये प्रकृति प्रत्यय अपि वदन्ति एव तथैव अनन्तरम् अस्ति एव तद्धित प्रत्ययः तद्धित प्रत्यय मध्ये अपि तथैव एते शब्दैः साकं मिलित्वा नूतन शब्दस्य सृष्टिं कुर्वन्ति यथा अण इण्यत् एते सर्वे प्रातिपादिकेन साकं मिलित्वा योजनं भूत्वा एव एतेषां सृष्टिः भवति अन्ते अस्ति एव स्त्री प्रत्ययः स्त्री प्रत्यये के सन्ति टाप् गीप् गीस् एते सर्वे स्त्री प्रत्यये एव समागच्छन्ति एव सामान्यरूपेण ज्ञातवन्तः सम्प्रति प्रत्यय इत्युक्ते किं पुनश्च प्रत्ययस्य का परिभाषा अस्ति प्रत्यय नाम कति विभागाः सन्ति प्रत्ययस्य कति विधाः वर्तन्ते प्रत्येक प्रत्ययानां विषये सामान्य ज्ञानम् अभवत् एव सम्प्रति स्त्री प्रत्यय विषये सामान्यरूपेण चर्चां कुर्मः एव स्त्री प्रत्यय इत्युक्ते यस्य प्रत्ययस्य प्रयोगद्वारा स्त्रीलिङ्गरूपस्य ज्ञानम् आगच्छति तदेव उच्यते स्त्री प्रत्ययः यथा नाम बालकः अस्ति पुल्लिङ्गं दर्शयति इदानीं बालिका इति भवति चेत् तत्र स्त्रीलिङ्गं बोधयति अत्र बालिका मध्ये यस्य प्रत्ययस्य प्रयोगः अभवत् तदेव उच्यते स्त्री प्रत्ययः इति स्त्री प्रत्यय मध्ये के प्रत्ययाः सन्ति टाप् गाप् चाप् गीप् गीस् गीन् ऊङ् च एते सर्वे के वर्तन्ते स्त्री प्रत्ययस्य केचन भागाः एव किन्तु व्यवहारदृष्ट्या अधिकाधिक व्यवहारं भवति टाप् प्रत्ययस्य गीप् गीस् प्रत्ययस्य एव अधिकाधिक व्यवहारः भवति एव अत्र प्रारम्भिकसमये पश्यन्तु टाप् प्रत्यय इत्युक्ते किं टाप् प्रत्ययस्य का परिभाषा अस्ति एकवारम् अवगच्छन्तु अजाद्यता स्टाप् इत्युक्ते अजादिगणस्य इत्युक्ते एते ये केपि येषां शब्दानाम् अन्ते किं भवति अकार आगच्छति अजादि शब्देभ्यः स्त्रीलिङ्गे टाप् प्रत्ययः येषां शब्दानाम् अन्ते अकार आगच्छति तेषां किं भवेत् आकार टाप् प्रत्यय इत्युक्ते आकार भवेत् यथा अजः अजः इति अस्ति चेत् तस्य परिवर्तनम् अजा इति भवति चतुरः इति अस्ति चेत् तस्य परिवर्तनं चतुरा इति भवति अश्वः इति अस्ति चेत् तस्य परिवर्तनं अश्वा इति भवति सर्वा इति अस्ति चेत् तस्य परिवर्तनं सर्वा इति भवति एव तथैव गीप् प्रत्यय विषये अपि पश्यन्तु एतत् टाप् प्रत्ययवत् गीप् प्रत्यय मध्ये विषये पश्यन्तु ऋणेभ्यो गीप् अत्र किम् उल्लिखितः अस्ति ऋणेभ्यो गीप् इत्युक्ते ऋणेभ्यो प्रारम्भिकसमये पश्यन्तु ऋकार ऋ इत्युक्ते ऋकार ऋकार पुनश्च नकार अन्त अत्र वदति सः ऋकारान्त अथवा नकारान्त शब्दानां गीप् प्रत्ययः भवति गीप् प्रत्यय इत्युक्ते दीर्घैकारः इति भवति एव किं वदति ऋणेभ्यो गीप् अत्र सूत्रस्य अर्थं भवति ऋकारान्त अथवा नकारान्त शब्दानां गीप् प्रत्ययः भवेत् एव यथा कर्तृ अस्ति चेत् कर्तृ भवेत् कर्तृ मध्ये भवन्तः द्रष्टुमर्हन्ति ऋकार अस्ति तथैव गुणिन् इति अस्ति गुणिन् शब्द मध्ये अपि नकारान्त अस्ति तथैव दण्डिन् इति मध्ये अपि नकार अस्ति अतः एतेषु क्षेत्रेषु एतेषां परिवर्तनं भवति एव मुख्यरूपेण प्रत्ययद्वयं भवति एकं भवति गीप् प्रत्यय अन्यम् एकं भवति टाप् प्रत्यय टाप् प्रत्यय कुत्र भवति नाम अकार अन्तः भवति चेत् तत्र टाप् प्रत्यय भवति अन्येषु स्थानेषु ऋकार अथवा नकार ऋकारान्त अथवा नकारान्त शब्दानाम् अपि गीप् प्रत्यय भवति एव सम्प्रति प्रश्नोत्तराणां विषये चर्चां कुर्मः एव प्रथमः शब्दः अस्ति हिमशब्दस्य स्त्रीलिङ्गरूपं किं भवति अत्र प्रश्नः भवति हिमशब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति हिमानि होमानि मिनि हिमानि एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव हिमशब्दस्य स्त्रीलिङ्गरूपं किं भवति मित्राणि अत्र पश्यामः चेत् हिमशब्दस्य स्त्रीलिङ्गरूपं भवति हिमस्य हिमानि हिमस्य हिमानि इति रूपमेव अत्र शुद्धं भवति एव परवर्ती प्रश्नं प्रति सम्प्रति गच्छामः द्वितीयप्रश्नं प्रति भवन्तः अपि स्वस्य उत्तरमपि कमेण्ट् बाक्स् मध्ये लिखन्तु एव एतेषां PDF अपि भवन्तः प्राप्स्यन्ते टेलिग्राम्तः टेलिग्राम् मध्ये अपि प्रविशन्तु परवर्ती प्रश्नः अस्ति महाराजशब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति महाराजशब्दस्य स्त्रीलिङ्गरूपं किं भवति महाराज महाराजी महाराजी अथवा महाराजिः एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव महाराजशब्दस्य स्त्रीलिङ्गरूपं किं भवति इति अत्र प्रश्नं करोति एव पश्यामः चेत् अत्र समीचीनं विकल्पं भवति ऑप्शन बी अथवा सी उभयमेव अत्र शुद्धं भवति यतोहि उभयत्र एव महाराजी महाराजी एव लिखितमस्ति कदाचित् परीक्षासु विसर्ग कदाचित् अत्र भविष्यति अथवा हर्षैकारः भविष्यति अतः
किन्तु अत्र पश्यामः चेत् अत्र नाम उत्तरद्वयमेव शुद्धं भवति। महाराज शब्दस्य स्त्रीलिङ्गरूपं भवति महाराजी इति। महाराज महाराजी एवमेवं शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः एव। पश्यामः तृतीय प्रश्न किमस्ति। भवन्तः उत्तराणि अपि अत्र कमेण्ट् बाक्स् मध्ये लिखन्तु एव। शिक्षकशब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? शिक्षकशब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? शिक्षिका चत्वारि विकल्पाः सन्ति, एकवारं पठामि। शिक्षकशब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? शिक्षिका, शिक्षकी, शिक्षिकी, शिक्षका। अत्र भवन्तः द्रष्टुम् अर्हन्ति। एकं सरलम् उपायमपि वदामि। तत्र किं वदति प्रारम्भिकसमये टाप् प्रत्ययः कुत्र भवति इत्युक्ते टाप् इत्युक्ते आकार, आकारस्य प्रयोगं कुत्र करिष्यन्ति? अजादिद्य अजादि शब्देषु इत्युक्ते येषाम् अन्तः अकार भवति, येषाम् अन्ते अकार अस्ति तेषां भवान् किं कर्तुम् अर्हति? आकाररूपेण परिवर्तयितुम् अर्हति एव। शिक्षक इति शब्दस्य स्त्रीलिङ्गरूपं कं भविष्यति अत्र तथैव पश्यामः चेत् शिक्षिका इति। शिक्षकशब्दस्य स्त्रीलिङ्गरूपं शिक्षिका इति भवति। यतोहि अन्य कुत्रापि आकार नास्ति एव, अत्रैव आकार अस्ति, अतः सम्यक् विकल्पः अत्र भवति शिक्षकशब्दस्य स्त्रीलिङ्गरूपं शिक्षिका इति। परवर्ती प्रश्नं प्रति गच्छामः। भवशब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? भवशब्दस्य स्त्रीलिङ्गरूपं किं भवति? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। भवशब्दस्य स्त्रीलिङ्गरूपं भवनी हर्षैकार अस्ति, भवानी दीर्घैकार अस्ति, भवनी दीर्घैकार अस्ति, भवानी दीर्घैकार अस्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। ध्यानं दातव्यं। हर्षैकार दीर्घैकारयोः एव अत्र नाम प्रभेदं दर्शयति, अतः समीचीनम् उत्तरं किं भवति भवन्तः वदन्तु एव। भवशब्दस्य स्त्रीलिङ्गरूपं भवति भवानी। भवशब्दस्य स्त्रीलिङ्गरूपं भवानी एव दीर्घैकार एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। पञ्चमः प्रश्नः। शुद्ध स्त्रीलिङ्गरूपं चिन्वतु। शुद्धं स्त्रीलिङ्गरूपं चिन्वतु। एकत्र, चतस्रः, द्विस्रः, तिस्रः। सम्यक् विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र संख्यावाचकात् पृच्छति एव। संख्यावाचकविषये एकवारं श्रावयामि एव। एकः पुल्लिङ्गः अस्ति चेत् स्त्रीलिङ्गः तस्य भवति एका। तथैव द्विशब्दस्य द्वय इति भवति चेत् तत्र आगच्छति द्वे। तथैव त्रि इति भवति चेत् तत्र आगच्छति तिस्रः। त्रि इति स्थाने तिस्रः इति रूपं शुद्धं भवति एव। तथैव चत्वारः अस्ति चेत् चतस्रः एतदेव शुद्धं भवति एव। अतः अत्र पश्यामः चेत् शुद्धम् उत्तरं किम् अस्ति? चतस्रः एव शुद्धं भवति। तृतीयविकल्पः एव, तृतीयविकल्पः एव शुद्धं भवति। एकः अस्ति चेत् तस्य परिवर्तने एका इति भवति। द्वि इति भवति चेत् तत्र एका इति भवति चेत् एतत् शुद्धं भवति। द्वे इति यत्र भवति चेत् एतदपि शुद्धं भवति। त्रिस्रः स्थाने यदि तिस्रः भवति चेत् एतदपि शुद्धं भवति एव। किन्तु इदानीं यदि पश्यामः चेत् अत्र सम्यक् भवति एव। शुद्धस्त्रीलिङ्गरूपं चतस्रः एतदेव शुद्धं भवति एव। परवर्ती प्रश्नः अस्ति षष्ठः प्रश्नः। हनुमत् शब्दस्य स्त्रीलिङ्गरूपं किम्? हनुमति, हनुमति हर्षैकार अस्ति, हनुमन्ति, हनुमन्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। हनुमत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? अत्र सम्यक् उत्तरं भवति हनुमत् शब्दस्य स्त्रीलिङ्गरूपं भवति हनुमति इति। नकारान्त तत्र आसीत् खलु गिप् प्रत्ययः भवेत् कुत्र कुत्र इत्युक्ते ऋकारान्त अथवा नकारान्त शब्देषु एव दीर्घैकार अथवा गिप् प्रत्ययः भवेत् एव। तथैव अत्र भवन्तः द्रष्टुम् अर्हन्ति तथैव परिवर्तनं भवति। हनुमत् शब्दस्य स्त्रीलिङ्गरूपं भवति हनुमति इति। हनुमत् हनुमति रूपमेव शुद्धं भवति। अन्ये यथा अस्ति हनुमतिः चतुर्थविकल्पः शुद्धं नास्ति, हनुमन्ति अपि शुद्धं न भवति, हनुमन्ति अपि दीर्घैकार अपि शुद्धं न भवति एव, शुद्धं भवति हनुमति रूपमेव। परवर्ती प्रश्नं प्रति गच्छामः एव। धनवान् शब्दस्य स्त्रीलिङ्गरूपं किं भवति? धनवान् शब्दस्य स्त्रीलिङ्गरूपं पूर्वमेव उक्तवान् एव। गिप् प्रत्ययः कुत्र भवेत्? यत्र नकार अथवा ऋकार भवेत् एव। नकार अथवा ऋकार स्थाने एव भवन्तः परिवर्तयितुम् अर्हन्ति दीर्घैकार रूपेण। अत्र पश्यन् धनवतिः धनवतिः, धनवता, धनवती, धनवती दीर्घैकार अस्ति। सम्यक् उत्तरं ये जानन्ति वदन्तु एव। धनवान् इस शब्दस्य स्त्रीलिङ्गरूपं किं भवति? धनवान् शब्दस्य स्त्रीलिङ्गरूपम् अत्र भवति धनवती इति। कथम् इत्युक्ते धनवान् नकार अस्ति, तत्र गिप् प्रत्यय मध्ये वदति।
ऋणेभ्यो गिप् एतद् नियमानुसारेण किं भवति नकारस्य स्थाने तकारस्य आदेशः भवति पुनश्च त्रकारस्य अपि दीर्घैकारः भवति एव अतः सम्यक् उत्तरम् अत्र भवति धनवान् धनवती इति रूपमेव तस्य शुद्धं भवति एव परवर्ती प्रश्नं गच्छामः शुद्ध स्त्रीलिंग रूपं चिनोतु ग्राहिका घातका चटिका धार्मिका सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव शुद्धं स्त्रीलिंग रूपं चिनोतु ग्राहिका घातका चटिका धार्मिका अत्र उत्तरद्वयमेव शुद्धं भवति एकं भवति ग्राहिका अन्यमेकम् अस्ति धार्मिका ग्राहिका इति कथं शुद्धं पश्यन्तु ग्राहक इति शब्दस्य स्त्रीलिङ्गरूपं भवति ग्राहिका इति तथैव धार्मिका इति शब्दं पश्यन्तु धार्मिकः इति पदस्य एव स्त्रीलिङ्गरूपं भवति धार्मिका इति अतः सर्वदा ध्यानं दातव्यमेव सर्वत्र तथा नास्ति यथा घातक इत्यस्य परिवर्तनं भवेत् एव घातका इति अपि लिखन्ति तद् अशुद्धं भवति एव तथैव चटक चटिका अपि अशुद्धं भवति अतः एतेषु विषयेषु सर्वदा ध्यानं दातव्यमेव परवर्ती प्रश्नं प्रति गच्छामः नवम प्रश्नः अस्ति इन्द्रस्य मानवी स्त्री का प्रश्नः अस्ति इन्द्रस्य मानवी स्त्री का सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव इन्द्राणी इन्द्री इन्द्राणी अथवा इन्द्राणी ऑप्शन ए पुनश्च डी समानः एव अस्ति एव इन्द्रस्य मानवी स्त्री का एतत् प्रश्नं भवति एव सम्यक् उत्तरं ये जानन्ति वदन्तु एव तत्र कमेण्ट् बाक्स् मध्ये इन्द्रस्य मानवी स्त्री का पश्यामः चेत् तत्र समुचितविकल्पं भवति इन्द्रस्य मानवी स्त्री भवति इन्द्राणी अत्र सम्यक् विकल्पः भवति एव विकल्पद्वयम् अस्ति एव ऑप्शन ए पुनश्च ऑप्शन डी उभयमेव शुद्धं भवति एव अत्रापि तर्हि परवर्ती प्रश्नं प्रति गच्छामः आचार्यस्य पत्नी दशमः प्रश्नः अस्ति आचार्यस्य पत्नी का भवति एतादृशः प्रश्नः बहुवारम् आगच्छति स्वयम् अध्यापिका का पुनश्च आचार्यस्य पत्नी का एतादृशः प्रश्नः बहुवारं परीक्षासु समागच्छति एव तत्र आचार्यस्य स्वयम् अध्यापिका या भवति सा भवति आचार्या किन्तु आचार्यस्य पत्नी या भवति सा भवति आचार्यिणी तथा प्रश्नान् एकवारं पुनश्च पश्यामः विकल्पान् अपि पश्यामः आचार्यस्य पत्नी आचार्याणा आचार्यिणी हर्षिकार अस्ति आचार्यानि आचार्याणि समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव आचार्यस्य पत्नी का भवति अत्र सम्यक् विकल्पः भवति आचार्यस्य पत्नी तृतीय विकल्पः सी विकल्पः आचार्यानि इति आचार्यानि एतदेव शुद्धम् उत्तरं भवति आचार्यस्य पत्नी आचार्यानि यदि प्रश्नं भवति स्वयम् अध्यापिका का स्वयम् अध्यापिका आचार्या आचार्या एव स्वयम् अध्यापिका भवति आचार्यानि भवति आचार्यस्य पत्नी एव तथैव परवर्ती प्रश्नं प्रति गच्छामः यवनानां लिपि अत्यन्तं महत्वपूर्ण भागः भवति यवनानां लिपि प्रश्नम् एवं प्रकारेण आगच्छति दुष्टयवः किमस्ति अथवा यवनस्य स्त्री का यवनानां लिपि का एतादृशः प्रश्नः आगच्छति यवनः इत्युक्ते भवति मुस्लिमः एव यवनानां लिपि यवनी यवनानि यवानि अथवा यवनानि वययानि अभवत् एव यवनानि सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव पश्यामः चेत् तत्र समीचीनः विकल्पः भवति एव यवनानि इति यवनानां तत्र लिपि भवति यवनानि किन्तु प्रश्नः इति भवति यवनस्य पत्नी का अथवा यवनस्य स्त्री का तत्र लिखितुं वयं पारयामः यवानि इति किन्तु यवनानां लिपि भवति यवनानि इति एव परवर्ती प्रश्नं प्रति गच्छामः द्वादश प्रश्नः अस्ति शूद्रस्य स्त्री तथैव प्रश्नम् अन्यमेकं भवति शूद्रस्य स्त्री एतस्यापि एतस्मात् अपि प्रश्नद्वयं भवति कदाचित् शूद्रजातीया स्त्री किम् उच्यते शूद्रस्य स्त्री किम् उच्यते एतादृशः प्रश्नः भवति एव शूद्रजातीया स्त्री या भवति सा भवति शूद्रा शूद्रजातीया स्त्री शूद्रा भवति किन्तु शूद्रस्य स्त्री का भवति अत्र विकल्पान् पश्यन्तु शूद्रा दीर्घौ शूद्रा शूद्री शूद्री एकस्मिन् स्थाने हर्षः अस्ति अन्यस्मिन् स्थाने दीर्घौ अस्ति अतः एतेषु विषयेषु अपि ध्यानं दातव्यमेव शूद्रस्य या स्त्री भवति सा भवति शूद्री का अस्ति नाम तालव्यसकारे दीर्घोकारस्य प्रयोगः एव शूद्रस्य स्त्री शूद्री एवं शुद्धं भवति एव परवर्ती प्रश्नं प्रति गच्छामः त्रयोदश प्रश्नः अस्ति प्रियतर शब्दस्य स्त्रीलिङ्गरूपे किं भवति प्रियतर शब्दस्य स्त्रीलिङ्गरूपं किं भवति इति प्रश्नमस्ति एव प्रियतरी प्रियतरी उभयत्र एकस्मिन् स्थाने हर्षैकारस्य ध्यानं ददाति अन्यस्मिन् स्थाने दीर्घैकारस्य एव प्रियतरा एकस्मिन् स्थाने दीर्घैकारः अस्ति तथैव डी विकल्पः मध्ये प्रियतरा एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव
पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति प्रियतर शब्दस्य स्त्रीलिङ्गरूपं भवति प्रियतरा इति। प्रियतर प्रियतरा। प्रारम्भिकसमये वयं दृष्टवन्तः टाप् प्रत्ययः कुत्र भवति अजादिशब्दगणेषु। अज इत्युक्ते अकारान्तशब्दः अस्ति। प्रियतर अत्र अकारान्ते अस्ति, अतः अत्र समीचीनं विकल्पः भवति प्रियतरा इति। प्रियतर प्रियतरा। परवर्ती प्रश्नं प्रति गच्छामः। 14 प्रश्नः। पश्यत् शब्दस्य स्त्रीलिङ्गरूपं किं भवति? पश्यत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? पश्यन्ति, पश्यति, पश्यन्ति, पश्यति। पश्यत् शब्दः शत्रुप्रत्ययान्त शब्दः अस्ति, अत्र सम्यक् विकल्पः भवति पश्यन्ति इति। पश्यतस्य स्त्रीलिङ्गरूपं भवति पश्यन्ति इति। शत्रुप्रत्यय शब्दानां कथं परिवर्तनं भवति? मूलशब्दः भवति पश्यत्, एतस्य पुल्लिङ्गरूपं भवति पश्यन् इति, एतस्य स्त्रीलिङ्गरूपं भवति पश्यन्ति इति। तथैव सर्वत्र भवति, यथा गच्छत्, गच्छन् इति पुल्लिङ्गरूपम् अस्ति, गम् धातु शत्रुप्रत्यययोगेन मूलशब्दः भवति पश्यत्, पुल्लिङ्गः भवति पश्यन्, स्त्रीलिङ्ग पश्यन्ति। तथैव गम् धातुः योगे गच्छत्, गच्छन् पुल्लिङ्गे, गच्छन्ति स्त्रीलिङ्गे रूपे भवति एव। परवर्ती प्रश्नः प्रति गच्छामः। अग्नेः पत्नी। 15 प्रश्नः अस्ति एव। अग्नेः पत्नी। अग्नायी, अग्नायी दीर्घैकार अस्ति, अग्नि, अग्नेयी। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अग्नेः पत्नी का अस्ति? अग्नेः पत्नी अग्नायी रूपमेव शुद्धं भवति। अग्नेः पत्नी अग्नायी रूपं शुद्धम् अस्ति एव, दीर्घैकार भवेत् एव। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्थशब्दस्य स्त्रीलिङ्गे रूपे किं भवति? पुनरेकवारं संख्यावाचकशब्देषु एव अस्ति प्रश्नः। चतुर्थशब्दस्य स्त्रीलिङ्गे रूपे किं भवति? तत्रापि उक्तवान्, पुनश्च अत्र स्थापयामि। संख्यावाचकानां कथं भवति? एक इति शब्दस्य परिवर्तनम् एका इति भवति। पुनश्च द्वि इति शब्दस्य द्वे इति आगच्छति, द्वि शब्दस्य द्वे इति भवति। पुनश्च त्रिशब्दस्य तिस्रः इति भवति, चतुर्शब्दस्य चतस्रः इति भवति एव। किन्तु अत्र पूर्णवाचकेषु एव प्रश्नः अस्ति। ते तु संख्यावाचकः आसीत्, किन्तु अत्र पूर्णवाचकः अस्ति। पूर्णवाचकः इत्युक्ते प्रथम इति पूर्णवाचकः अस्ति। प्रथम इति शब्दस्य स्त्रीलिङ्गरूपं प्रथमा भवति। तथैव द्वितीयस्य द्वितीया भवति। तृतीयस्य अत्र सम्यक् विकल्पः भवति चतुर्थी इति। अत्रापि भवन्तः पश्यन्तु, विकल्पद्वयं समानः एव अस्ति एव। विकल्प बी पुनश्च विकल्प डी अपि समानः एव अस्ति एव। चतुर्थशब्दस्य स्त्रीलिङ्गरूपं किं भवति? चतुर्थी एव, शुद्धमेव भवति एव। विकल्प डी अथवा बी अथवा डी उभयमेव चेतुम् अर्हन्ति। यथा प्रथम प्रथमा, द्वितीय द्वितीया, तृतीया भवति, अनन्तरं चतुर्थी इति आगच्छति, पञ्चम पञ्चमी आगच्छति, षष्ठ षष्ठी भवति। अतः पूर्णवाचके प्रथमतः तृतीयपर्यन्तं समान, अनन्तरं दीर्घिकारस्य एव आगमनं भवति एव। परवर्ती प्रश्नः अस्ति 17 प्रश्नः। कृत्रिमा भूमि। कृत्रिमा भूमिका अस्ति स्थली, स्थला, स्थली, स्थलय। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कृत्रिमा भूमिका स्थली, स्थला, स्थली, स्थलस्य। पश्यामः चेत् अत्र समीचीनं विकल्पं भवति कृत्रिमा भूमि भवति स्थला इति। स्थला, कृत्रिमा भूमि स्थला। यदि पश्यामः चेत् अकृत्रिमा भूमिका भवति स्थली। अवगच्छन्ति खलु? प्रश्नं भिन्नभिन्नरूपेण भवितुम् अर्हन्ति एव। स्थला इति अस्ति चेत् कदाचित् प्रश्नः स्थली इति अपि प्रष्टुम् अर्हति एव। परवर्ती प्रश्नं प्रति गच्छामः। सूर्यस्य मानवी स्त्री, क्षम्यतां, सूर्यस्य मानवी स्त्री का? सूर्या, सूरी, सूरी, सूरी। दीर्घैकारस्य पुनश्च हर्षोकारस्य एतयोः एव प्रभेदं दर्शयति एव। सूर्यस्य मानवी स्त्री का? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति सूरी इति। सूर्यस्य मानवी स्त्री भवति सूरी इति आगच्छति एव, सम्यक् विकल्पम् एव। तत्रापि ध्यानं दातव्यं, दीर्घैकार भवेत् पुनश्च दीर्घौकार अपि भवेत् एव। यदि दीर्घौकार दीर्घैकार नास्ति चेत् अशुद्धं भवति एव, अतः ध्यानं दातव्यं सूरी इति। सूर्यस्य देवी स्त्री का भवति? सूर्यस्य देवी स्त्री भवति सूर्या। अत्रापि ध्यानं दातव्यं, सूर्यस्य पत्नी द्वयं भवति, एकं भवति सूर्यस्य देवी स्त्री भवति सूर्या, सूर्यस्य मानवी स्त्री भवति सूरी। तथैव स्थला अपि कृत्रिमा भूमि भवति स्थला, अकृत्रिमा भूमि अथवा प्राकृतिक भूमि भवति स्थली एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रयुक्ता, प्रयुक्ता भूत्या पतिमति, पतिमति, पतिवत्नी, पतिवत्नी। एवं प्रकारेण 4 विकल्पाः सन्ति एव। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। प्रयुक्ता भूत्या पतिमति एव शुद्धं भवति एव।
परवर्ती शब्द अस्ति कर्तृशब्दस्य स्त्रीलिङ्गरूपं किं भवति। एतस्मिन् विषये प्रारम्भिकसमये एव अहं स्पष्टतां कृतवान्। ऋणोभ्यो गीप् इति अर्थात कथनस्य अभिप्राय ऋकारान्त अथवा नकारान्त भवति चेत् तत्र दीर्घैकार भवति इति। अतः तदनुगुणम् अत्र ऋकारान्त अस्ति, अतः दीर्घैकार भवेत् एव। कर्तृशब्दस्य स्त्रीलिङ्गे किं भवति, कर्त्री, कर्ता, कर्त्री, कर्त्री। सम्यक् विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। कर्तृशब्दस्य स्त्रीलिङ्गरूपं किं भवति, पश्यामः चेत् तत्र समीचीनं विकल्पः भवति। कर्तृशब्दस्य स्त्रीलिङ्गरूपं भवति कर्त्री इति, एतद् रूपमेव शुद्धं भवति। अत्र रकारस्य लोपः जातः। परवर्ती प्रश्नः अस्ति विवाहिता स्त्री का। पाणि गृहीति, पाणि गृहीता, पाणि गृहीति, पाणि गृहीता। हर्षैकार दीर्घैकारयोः एव प्रभेदं दर्शयति। विवाहिता स्त्री का भवति, सम्यक् विकल्पं यदि पश्यामः चेत् पाणि गृहीति इति भवति। विवाहिता स्त्री भवति पाणि गृहीति इति। केषुचित् स्थानेषु प्रश्नम् आगच्छति रक्षिता स्त्री भवति पाणि गृहीता, रक्षिता स्त्री भवति पाणि गृहीता, किन्तु विवाहिता स्त्री भवति पाणि गृहीति इति। रक्षिता स्त्री इत्युक्ते इदानीं ट्रेण्ड् चलति खलु, रिलेशन्शिप् तदेव उच्यते एव रक्षिता स्त्री इति। परवर्ती प्रश्नं प्रति गच्छामः। उपकारिन् शब्दस्य स्त्रीलिङ्गरूपे किं भवति। उपकारिन् शब्दस्य स्त्रीलिङ्गरूपं किं भवति, पश्यामः चेत् अत्र समीचीनं विकल्पं भवति उपकारिणी इति। चत्वारः सन्ति एव। उपकारिणी दीर्घैकार अत्र अस्ति। उपकारी इति सी विकल्पः अस्ति, अत्र तु न भवति एव, नकारस्य लोपं करोति। उपकारिणी अर्थापि हर्षै दीर्घैकारयोः प्रभेदं दर्शयति, यतः सम्यक् विकल्पः भवति अत्र उपकारिन् उपकारिणी इति। परवर्ती प्रश्नः अस्ति दर्शयत् शब्दस्य स्त्रीलिङ्गरूपे किम् अस्ति। दर्शयन्ति, दर्शयति, दर्शयन्ति, दर्शयति। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। दर्शयत् शब्दस्य स्त्रीलिङ्गरूपे किम् अस्ति, पश्यामः चेत् अत्र समीचीनः विकल्पः भवति एव। दर्शयत् शब्दस्य स्त्रीलिङ्गरूपं भवति दर्शयन्ति इति। यद्यपि दर्शयन्त् गीप् प्रत्ययः कथं भवति, ऋणोभ्यो गीप् इति सूत्रानुसारं भवति, किन्तु बहूनां चिन्तनं भवति दर्शयत् अत्र तु नकार नास्ति कथम् अभवत्। पश्यन्तु, यत्र नकार नास्ति तद् मूलरूपं भवति एव। दर्शयत् एतद् मूलरूपम् अस्ति, एतस्य पुल्लिङ्गरूपं किं भवति, दर्शयन् भवति। दर्शयन्, दर्शयन्ति एव शुद्धं भवति एव, सत्रप्रत्ययोग भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। बृहत् शब्दस्य स्त्रीलिङ्गरूपं किं भवति। बृहत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति। बृहति, बृहति, बृहन्ति, बुहति। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। बृहत् शब्दस्य स्त्रीलिङ्गरूपं किं भवति, सम्यक् विकल्पः अत्र भवति बृहति इति। बृहत् शब्दस्य स्त्रीलिङ्गरूपं भवति बृहति। परवर्ती प्रश्नः अस्ति निर्भीका शब्दस्य स्त्रीलिङ्गरूपे किं भवति। निर्भीका शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति। निर्भीका, निर्भीकी, निर्भीका दीर्घैकार अस्ति। निर्भीकी, निर्भीकी। हर्षै दीर्घे पुनः हर्षै दीर्घयोः मध्ये एव अत्र प्रभेदं दर्शयति एव। सम्यक् विकल्पः अत्र भवति निर्भीका शब्दस्य स्त्रीलिङ्गरूपं भवति निर्भीका इति। निर्भीका शब्दस्य स्त्रीलिङ्गरूपं भवति निर्भीका इति। परवर्ती प्रश्नं प्रति गच्छामः। श्वशुरः इति शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति। श्वशुः, श्वशुः, श्वशः, श्वशुः। चत्वारः विकल्पाः सन्ति एव। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। श्वशुरः इति शब्दस्य स्त्रीलिङ्गरूपं किं भवति। मातृभाषा एतस्य शुद्धम् उत्तरं तु वयं जानीमः एव, किन्तु संस्कृतेन तस्य मूलरूपं किं भवति। श्वशुरः इति शब्दस्य स्त्रीलिङ्गरूपं भवति श्वशुः, श्वशुः इति। अत्र भवन्तः द्रष्टुम् अर्हन्ति दीर्घोकार भवेत् एव। श्वश्रुः, श्वशुरः शब्दस्य स्त्रीलिङ्गरूपं भवति श्वश्रुः इति। दीर्घोकार एव तत्र। परवर्ती प्रश्नं प्रति गच्छामः। वैश्यजातीया स्त्री का भवति। वैश्यजातीया स्त्री का। चत्वारः विकल्पाः सन्ति। वैश्या, वैशी, वैशी, वैश्या। सम्यक् विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। वैश्यजातीया स्त्री के भवन्ति। वैश्यजातीया स्त्री भवन्ति वैश्या इति। व मध्ये ऐकार आगच्छति, स्या इति आगच्छति। वैश्यजातीया स्त्री वैश्या। एतस्य वैश्या इति शब्दस्य अर्थं किम् अस्ति। वैश्यस्य स्त्री च सा भवति वैश्या। परवर्ती प्रश्नं प्रति गच्छामः। अष्टानाम् अध्यायानां समाहारः कः। अष्टानाम् अध्यायानां समाहारः कः। अष्टानाम् अध्यायानां समाहारः भवति अष्टाध्यायी इति। तत्र अष्टाध्यायी इत्यस्य अपि रचनाकारः अपि पाणिनिः भवति एव, अतः जानन्ति एव। अष्टानाम् अध्यायानां समाहारः अष्टाध्यायी। परवर्ती प्रश्नं प्रति गच्छामः। अग्नेः पत्नी, अग्नेः पत्नी एतस्य शुद्धम् उत्तरं किम् अस्ति।
अग्नेः पत्नी। पश्यामः चेत् अत्र शुद्धम् उत्तरं भवति अग्नेः पत्नी अग्नायी इति। पूर्वमपि एतस्य उत्तरं वयं दृष्टवन्तः एव, अग्नेः पत्नी अग्नायी। परवर्ती प्रश्नं पश्यन्तु, हनुमत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? हनुमत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? हनुमति, हनुमति, हनुमन्ति, हनुमन्ति। हनुमत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? हनुमत् शब्दस्य स्त्रीलिङ्गरूपं भवति हनुमति इति। हनुमत् हनुमति रूपमेव शुद्धं भवति एव। मित्राणि, एते एव अद्यतन केचन प्रश्नाः आसन्, येषां सम्पर्के सम्प्रति वयं विस्तृतरूपेण चर्चां कृतवन्तः। सम्प्रति भवन्तः यथा सम्भवति तथा भवन्तः एतस्य लिङ्क् अपि सर्वत्र सम्प्रसारयितुमपि अर्हन्ति। पुनः मिलामः मित्राणि आगामिसप्ताहे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः।